जयलाभ यश यस्तोत्र दत्तात्रेयं महात्मानं वरदं भक्तवत्सलं प्रपन्नार्तिहरं वन्दे स्मर्तृगामी समावतु दीनबन्धुं कृपा सिन्धुं सर्वकारणकारणं सर्वारक्षाकरं वन्दे स्मर्तृगामी समावतु शरनागतदीनार्तपरित्राणपरायणम् नारायणं विभुं वन्दे स्मर्तृगामी समावतु सर्वानर्थहरं देवं सर्वमङ्गलमङ्गलं सर्वक्लेशहरं वन्दे स्मर्तृगामी समावतु शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः भक्ताभीष्टप्रदं वन्दे स्मर्तृगामी समावतु सर्वरोगप्रशमनं सर्वपीडानिवारणं तापप्रशमनं वन्दे स्मर्तृगामी समावतु ब्रह्मण्यं धर्मतत्त्वज्ञं भक्तकीर्तिविवर्धनम् आपदुद्धरणं वन्दे स्मर्तृगामी समावतु जन्मसंसारबन्धघ्नं स्वरूपानन्ददायकम् निःश्रेयसप्रदं वन्दे स्मर्तृगामी समावतु जयलाभयशः कामदातुर्दत्तस्य यः स्तवं भोगमोक्षप्रदस्येमं प्रपठेत् सकृति भवेत् इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीवासुदेवानन्दसरस्वतिविरचितं जयलाभायशः प्राप्तिस्तोत्रं सम्पूर्णम्